विधेमते आराप्ते गोग्रपदपूर्णग्रे क्षेत्रीराय सुम्नमस्मेते अस्तु हरों हर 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 महादेव सुम्नमस्मेते अस्तु रक्षा च नु अधिच देवप्रदा च शर्मश्च दिव्रः सुहेतुकङ्गत्तसदं युवानं मृगन्न भीमामुपत्रमुग्रं मृणाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मिन्नवपुन्तसेनाः पर्णो रुद्रस्य हे तिरुवृणक्तवरत्वेषस्य दुर्मतिरघायो अवस्थिराङ्ग मघवद्भ्यस्तुरश्वमेढ्वस्तोकायतनयाय वृणय मीढष्ट अधिपट्लब्धे मीढष्टमस्यवतमस्यवो न सुवना भव परमे वृक्ष आयुधन्निधाय कृत्तिं मसानाचरपिनाकं विप्रधागे विकृतविलोहितनमस्ते अस्तु भगवहङ्ग यास्ते सहस्रं भयतयोन्यवस्यन्नूपं ददाङ्ग सहस्राणि सहस्रधा बाहवो समेतया ताशामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रतो ये रुद्रादिभूम्यां तेषां सहस्रयोजने वसन्मार्गन्मसि ॐ अस्मिन्महत्यन्नवे दर्क्षे भवाधीय नीलग्रीवास्तिकण्ठा सर्वाधक्षमाचराः नीलग्रीवास्तिकण्ठा दिवगं रुद्रा उपसृताः ये वृक्षेषस्पिञ्जर नीलग्रीवा विलोहिताः ये भूतानामधिपतयो वसिकासक्कवर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु बुधोजनानो ये पदां पदरक्षय ऐलभृदायुविदः ये तीर्थानि प्रचरन्तु श्रुकावन्तो निषङ्किणः य एतावन्तश्च भूयागुं षष्ठ दिशो रुद्राविदस्तिरे तेषागुं सहस्रयोजने वधन्मार्गन्मसि ॐ नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षविषवस्तेभ्यो दश प्राचेर्दश दक्षिण दश प्रतीचेर्दशोर्दीचेर्दशोद्वास्तेभ्यो नमस्ते नो मृणयं ददेयं विष्णो यश्च नो द्वेष्टि तं भोजम्भे ददामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मक्षयमामृतादु కొద్దిగా నీళ్ళేలాగా मृत्योर्मुक्षयमामृतादु यो रुद्रो अग्नौ यो अप्सयो ओषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टिः यस्वशस्वधन्वायो विश्वस्य क्षैति भेषजस्य यक्ष्वामहे सौ मनसाय रुद्रं नमो वद्येमशुरं दुवस्वाङ् एते सहस्रमेतं पाशा मृत्योमर्त्यायं तवेय तान् यज्ञस्य मायया सर्वान् यजामहे प्राणानां ग्रन्थरिसरुद्रो माविशान्तकः तेनां नेनाप्यायस्वाङ् नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवों शान्तिः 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 ॐ शान्तिः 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 ఓం ఇప్పుడు చేతిలో కొద్ది కొద్దిగా పందారు తీసుకుని కుడి చేతితోటి అలా చుట్టూ స్వామివారికి అలంకారం చేయాలి ఓం శాంతి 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 ఓం గర్భాష్టమే వత్సాష్టమే త్రైవిష్టమే త్రైవీచమే ద్విత్యవాడ్యమే ద్విత్యౌహీచమే పంచావిష్టమే పంచావీచమే త్రివత్సష్టమే త్రివత్సాచమే తుర్యవాడ్యమే తుర్యౌహీచమే अष्टवाचमे पष्टौहीचमे उक्षाचमे वशाचमर्षभश्चामे वेहश्चमे नड्वाञ्चमे धेनुश्चम आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां वेरकातल कोद्दिगे मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां एकाचमे त्रिस्रश्चमे पञ्चचमे सप्तचमे नवचमे एकादशचमे त्रयोदशचमे पञ्चदशचमे सप्तदशचमे नवदशचमे एकविंशतिश्चमे त्रयोविंशतिश्चमे पञ्चविंशतिश्चमे नवविंशतिश्चमे एकत्रिंशश्चमे त्रयस्त्रिंशश्चमे चतस्रश्चमे अष्टौचमे द्वादशचमे षोडशचमे विंशतिश्चमे चतुर्विंशतिश्चमे अष्टाविंशतिश्चमे द्वात्रिंशश्चमे षट्त्रिंशश्चमे चत्वारिंशश्चमे चतुश्चत्वारिंशश्चमे अष्टाचत्वारिंशश्चमे वाजश्च प्रसवश्च बीजश्च क्रतुश्च शुभश्च मूर्धा च व्यस्त्रियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडा देवहोर्मनुर्यज्ञिनी बृहस्पतिर्ब्धामदारशगं षड्विश्वे देवाः सूक्तवाच पृथिवी मातर्मामाहिंसे दांట్లో పాలు పెట్టాను సన్నదార వేలాగా मामाहिंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्याचकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै चतरो न वदन्तु ॐ
सहस्राक्षसहस्रपाद सभूमिं विश्वतो वृत्वा अत्यधिष्ठद्दशां गुरं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानः यदन्धेनातिरोहते एतावानस्य महिमा अतोऽज्ञायागुश्च पुरुषाः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्धवुदयेत् पुरुषः पादोऽस्याः भवात् पुनः ततो विष्टन्यक्रामतु शासनानसने अभि तस्माद् विराटजायत विराजो अधिपुरुषः स जातो अत्यरिच्यतः पश्चाद्भूमि मधो पुरः यत्पुरुषेण हविषा काय कुटिनि यत्पुरुषेण हविषा देवायज्ञमतन्वताः वसन्तो अस्यासीदाद्यं ग्रीष्मभस्य रद्धभिः हरूं हर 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 महादेवां ॐ ग्रीष्मभस्य रद्धभिः सप्तास्या संवरधया त्रिसप्तसमिधकृताः देवा इद्यज्ञं तं वानाः अभद्रं पुरुषं वसुं तं यज्ञं बर्हिष प्रभुक्षन्नु पुरुषं जातमग्रतः तेन देवा अयजन्ताः साभ्यार्षयश्चये तस्मात् यज्ञात् सर्वहुतः संभृतं मृषदाब्जं वसुस्तागश्चक्रेवायव्यानु आरण्यान् ग्राम्यासे हरूं हर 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 महादेव आरण्यान् ग्राम्यास्ते तस्मात् यज्ञात् सर्वहुतः रजस्सामानयज्ञरे छन्दागुंसयज्ञरे तस्मात् यजुस्तस्मादजायतां तस्मादस्व अजायन्तां एकेचो भयादतां गावो हजिज्ञरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः कतिधा विकल्पयन् मुखं किमस्य गौः बाहुकावोरुपाद उच्येते ब्राह्मण शूद्रो अजायत चन्द्रमामरसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च हरूं हर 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 महादेवा ब्राह्मणो चमकमासीत् बाहुराजन्यः कृतः ऊरूतदस्य द्वैस्यः अला सन्नदार्ग नीळिस्तुंडु ऊरूतदस्य द्वैस्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमामनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं श्रीकृष्णो द्यौः समवर्तत पद्भ्यां भूमिर्यस्त्रोत्राद् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारेय सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवदं यथास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रतिशिष्यतस्राहं तमेवं विद्वानमृते भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजं तदेवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानस्यं तत्र पूर्वे साध्यासन्ति देवाः अद्भुतः पृथिव्येरसाक्षा विश्वकर्मणः समवर्तताभि तस्य त्वष्टा विदधद्रूपमेधि तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तं आदित्यवर्णं तपसः परस्ताद् तमेवं विद्वानमृते भूतान्यः पन्था विद्यते जनाय प्रजापतिश्चर जगद्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपतयो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्जाय ब्राह्मये अर्चं ब्राह्मञ्जनयन्तः देव अग्रे तद्ब्रह्मण्यस्त्वैवां ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्र्योः रात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्याप्तम् इष्टं मनीषाणाम् अमुं मनीषाणाम् सर्वं मनीषाणाम् रक्षं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तुद्विपदे शं चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः
ఓం వసోద్ధారాం జుహోతి ఓం వసోద్ధారాం జుహోతి వసోర్మేధారా సతిజమా ఏషా హూయతే. ఇప్పుడు ఇగో ఈ నీళ్లు సన్న